ಪಿತೃಪಕ್ಷದ ಸಮಯದಲ್ಲಿ ಸ್ತುತಿಯನ್ನು ಪಠಿಸುವುದರಿಂದ ವಂಶಾವಳಿಯನ್ನು ಶುದ್ಧೀಕರಿಸಲು ಪೂರ್ವಜರ ಶಾಪಗಳನ್ನು ಅಂದರೆ ಪಿತೃದೋಷಗಳನ್ನು ತೆಗೆದುಹಾಕಲು ಮತ್ತು ಪೂರ್ವಜರಿಗೆ ಮತ್ತು ಜೀವಂತರಿಗೆ ಶಾಂತಿ ಮತ್ತು ಆಶೀರ್ವಾದವನ್ನು ತರಲು ವಿಷ್ಣುವಿನ ಅನುಗ್ರಹವನ್ನು ಕೋರುವುದು श्री श्रीसत्यात्मतीर्थविरचिता श्रीविष्णुपादस्तुति यदीयमाश्रितं पदं समस्तपापनाशकं स विष्णुरात्मसत्पदेषुभक्तिमाशु मे दिशेत् यदीशमाश्रितं पदं समस्तविघ्ननाशकं स विष्णुरात्मसत्पदे सुभक्तिमाशु मे दिशेत् यदीयमाश्रितं पदं समस्तदुःखनाशकं सविष्णुरात्मसत्पदे सुभक्तिमाशु मे दिशेत् यदीयमाश्रितं पदं समस्तपुण्यदायकं पुण्यदायकं सविष्णुरात्मसत्पदे सुभक्तिमाशु मे दिशेत् यदीयमाश्रितं पदं समस्तसौख्यदायकम् सविष्णुरात्मसत्पदे सुभक्तिमाशु मे दिशेत् यदीयमाश्रितं पदं समस्तभाग्यदायकं सविष्णुरात्मसत्पदे सुभक्तिमाशु मे दिशेत् यदीयमाश्रितं पदं समस्तशास्त्रबोधकं सविष्णुरात्मसत्पदे सुभक्तिमाशु मे दिशेत् यदीयमाश्रितं पदं समस्तकार्यसिद्धिदम् स विष्णुरात्मसत्पदे सुभक्तिमाशु मे दिशेत् यदीयमाश्रितं पदं समस्तदेवतोषकम् सविष्णुरात्मसत्पदे सुभक्तिमाशु मे दिशेत् यदीयमाश्रितं पदं समस्तसिद्धिमुक्तिदम् सविष्णुरात्मसत्पदे सुभक्तिमाशु मे दिशेत् यति सत्यात्मपदभाक् अभवद्विष्णुपादभाक् तदुक्तपदभाक् यस्तु स भवेद्विष्णुपादभाक् इति श्रीसत्यात्मतीर्थविरचित श्रीविष्णुपादस्तुतिः